ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇಂತಹ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ವರ್ಷಕ್ಕೆ ಒಮ್ಮೆ ಅಥವಾ 2 ಬಾರಿ ಮಾತ್ರ ಬರ್ತದೆ. ಯಾಕಂದ್ರೆ ಇವತ್ತು ಗಣಪತಿ ದೇವರನ್ನು ಆರಾಧಿಸುವ ಮಂಗಳವಾರದ ದಿನ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಬಂದಿದೆ. ಈ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿಯನ್ನು ಅಂಗಾರಕ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಎಂದು ಕೂಡ ಕರೆಯಲಾಗುತ್ತದೆ. ಜೊತೆಗೆ ಇವತ್ತು ಸುಕರ್ಮಾಯೋಗ ಮತ್ತು ಧೃತಿಯೋಗಗಳು ಕೂಡ ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ, ವಿಶೇಷ ಹಾಗೂ ತುಂಬಾ ಹೇರಳವಾಗಿ ಸಿಗುವ ಮಹಾಗಣಪತಿ ದೇವರ ಮಂತ್ರವೊಂದನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಕೃಷ್ಣ ರಾಜೇಂದ್ರರು ಬರೆದಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಮಹಾಗಣಪತಿ ಮಂಗಳ ಮಾಲಿಕಾ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಅತ್ಯಂತ ಭಕ್ತಿ ಹಾಗೂ ಪೂರ್ತಿ ನಂಬಿಕೆಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಒಂದರ ಮೇಲೊಂದು ಸಂಕಷ್ಟ ಬರ್ತಿದ್ರೆ ಮತ್ತು ತುಂಬಾ ಸಮಯದಿಂದ ಕಷ್ಟವನ್ನು ಅನುಭವಿಸ್ತಿದ್ರೆ ಅದು ಪರಿಹಾರವಾಗ್ತದೆ. ಭಕ್ತರ ಇಷ್ಟಾರ್ಥಗಳು ತುಂಬಾ ಬೇಗ ಈಡೇರ್ತವೆ. ಸೋಲುತ್ತಿರುವ ಕೆಲಸದಲ್ಲಿ ಕೂಡ ಜಯ ಸಿಗ್ತದೆ. ಪ್ರಸನ್ನತೆ ಅನ್ನುವುದು ಜೀವನದಿಂದ ಹೊರಗೆ ಹೋಗುವುದಿಲ್ಲ. ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳ ಕಾಟವಿದ್ರೆ ಅದು ದೂರವಾಗ್ತದೆ ಮತ್ತು ಸರ್ವಬಾಧೆಯಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳಿದ್ರೆ ಸಕಲ ದುಃಖ ಹಾಗೂ ಸಂಕಷ್ಟದಿಂದ ಶಾಶ್ವತವಾಗಿ ಮುಕ್ತಿ ಸಿಗ್ತದೆ. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿ ಹಾಗೂ ಸುಖ ಜೀವನಕ್ಕೆ ಇವತ್ತು 21 ಗರಿಕೆ ಹುಲ್ಲನ್ನು ಹಾಗೂ ಬೂಂದಿಲಾಡನ್ನು ಗಣಪತಿ ದೇವರಿಗೆ ಅರ್ಪಿಸಿ ಪೂಜೆ ಮಾಡಿ. ಈ ಮಂತ್ರದಲ್ಲಿ 3 ಸಾಲುಗಳಿವೆ ಮತ್ತು ಈ ಮಂತ್ರದ ಅರ್ಥ ಹೀಗಿದೆ: ಕಷ್ಟಹರ್ತ್ರೆ ಅಂದರೆ ಕಷ್ಟನಾಶ ಮಾಡುವುದು ಎಂದು, ದ್ವಿದೇಹಾಯ ಅಂದರೆ ಗಣೇಶ ದೇವರ 2 ರೂಪಗಳಾದ ಸಿದ್ಧಿಗಣಪತಿ ದೇವರು ಮತ್ತು ಬುದ್ಧಿಗಣಪತಿ ದೇವರು, ಭಕ್ತೇಷ್ಟ ಜಯದಾಯಿನೆ ಅಂದರೆ ಭಕ್ತರಿಗೆ ಇಚ್ಛಿತ ಫಲ, ಸಂಪತ್ತು ಹಾಗೂ ಜಯವನ್ನು ಕೊಡುವವರು ಎಂದು, ಶ್ರೀ ಚಾಮುಂಡಾಸು ಪುತ್ರಾಯ ಅಂದರೆ ಚಾಮುಂಡಿ ತಾಯಿಯ ಸುಪುತ್ರರು ಎಂದು, ಪ್ರಸನ್ನವದನಾಯಚ ಅಂದರೆ ಮುಖದಲ್ಲಿ ಪ್ರಸನ್ನತೆ ಇರುವವರು ಎಂದು, ವಿನಾಯಕಾಯ ವಿಭವೆ ಶ್ರೀ ಗಣೇಶಾಯ ಮಂಗಳಂ ಅಂದರೆ ಮಂಗಳ ಅಂದರೆ ಶುಭ ಫಲಗಳನ್ನು ಕೊಡುವ ದಿವ್ಯತ್ವವನ್ನು ಹೊಂದಿರುವ ವಿನಾಯಕ ಮತ್ತು ಗಣೇಶ ದೇವರು ಎಂದು ಅರ್ಥ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಶಿವದೇವರಿಗೆ ಏನು ಇಷ್ಟ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಡಿ ಎಲ್ಲವೂ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ರಾಧಿಕಾ HS. Radhika ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಅಂಗಾರಕ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿಯಲ್ಲಿ ಅಂಗಾರಕ ಎಂದರೇನು? ಎ ಸೂರ್ಯದೇವರು, ಬಿ ಚಂದ್ರದೇವರು, ಸಿ ಮಂಗಳದೇವರು, ಡಿ ಬುಧದೇವರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಮಹಾಗಣಪತಿ ಮಂಗಳ ಮಾಲಿಕಾ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಮಹಾಗಣಪತಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಆನ್ಲೈನಿಂದ ಅಗರಬತ್ತಿ ಖರೀದಿಸಲು ಇಚ್ಛಿಸುವವರು ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅಗರಬತ್ತಿಗಳನ್ನು ಖರೀದಿಸಬಹುದು. ನಿಮ್ಮ ಜೀವನದಲ್ಲಿ ಯಾವುದೇ ರೀತಿಯ ತೊಂದರೆ ಇದ್ದರೆ ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರ ಜ್ಯೋತಿಷ್ಯಾಲಯದ ಶ್ರೀ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯ ಗುರುಗಳನ್ನು ಸ್ಕ್ರೀನಲ್ಲಿ ಕಾಣಿಸುತ್ತಿರುವ ನಂಬರ್ ಮೂಲಕ ಸಂಪರ್ಕಿಸಬಹುದು. ಕಷ್ಟಹರ್ತ್ರೇ ದ್ವಿದೇಹಾಯ ಭಕ್ತೇಷ್ಟ ಜಯದಾಯಿನೇ ಶ್ರೀ ಚಾಮುಂಡಾಸು ಪುತ್ರಾಯ ಪ್ರಸನ್ನವದನಾಯ ಚ ವಿನಾಯಕಾಯ ವಿಭವೇ ಶ್ರೀ ಗಣೇಶಾಯ ಮಂಗಳಂ. ಕಷ್ಟಹರ್ತ್ರೇ ದ್ವಿದೇಹಾಯ ಭಕ್ತೇಷ್ಟ ಜಯದಾಯಿನೇ ಶ್ರೀ ಚಾಮುಂಡಾಸು ಪುತ್ರಾಯ ಪ್ರಸನ್ನವದನಾಯ ಚ ವಿನಾಯಕಾಯ ವಿಭವೇ ಶ್ರೀ ಗಣೇಶಾಯ ಮಂಗಳಂ. ಕಷ್ಟಹರ್ತ್ರೇ ದ್ವಿದೇಹಾಯ ಭಕ್ತೇಷ್ಟ ಜಯದಾಯಿನೇ ಶ್ರೀ ಚಾಮುಂಡಾಸು ಪುತ್ರಾಯ ಪ್ರಸನ್ನವದನಾಯ ಚ. विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च। विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च विनायकाय विभवे श्रीगणेशाय मङ्गलम्।